श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुंदरकांडे चतुर्थः सर्गः। स निर्जित्य पुरीं श्रेष्ठां लंकां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् कपिसत्तमः। अद्वारेण महाबाहुः प्राकारमभिपुप्लुवे प्रविश्य नगरीं लंकां कपिराजहितंकरः। चक्रेथ पादं सव्यं च शत्रूणां सतु मूर्धनि प्रविष्टः सत्वसंपन्नो निशायां मारुतात्मजः। स महापथमास्थाय मुक्तापुष्पविराजितं ततस्तु तां पुरीं लंकां रम्यामभिययौ कपिः। हसितोत्कृष्टनिनदैः तूर्यघोषपुरःसरैः वज्रांकुशनिकाशैश्च वज्रजालविभूषितैः गृहमेघैः पुरी रम्या बभासे द्यौरिवाङ्गुदैः प्रज्ज्वालतदालङ्का रक्षोगणगृहैः शुभैः। सीताभ्रसदृशैश्चित्रैः पद्मस्वस्तिकसंस्थितैः वर्धमानगृहैश्चापि सर्वतः सुविभूषितैः। तां चित्रमाल्याभरणां कपिराजहितंकरः राघवार्धं चरन् श्रीमान् ददर्श च ननन्द च। भवनात् भवनं गच्छन् ददर्श पवनात्मजः विविधाकृतिरूपाणि भवनानि ततस्ततः। शुश्रावमधुरं गीतं त्रिस्थानस्वरभूषितं स्त्रीणां मदसमृद्धानां दिवि चाप्सरसामिव। शुश्रावकाञ्चीनिनदं नूपुराणाञ्च निस्वनं सोपाननिनदांश्चैव भवनेषु महात्मनाम्। आस्फोटितनिनादांश्च क्षेलितांश्च ततस्ततः शुश्रावजपतां तत्र मन्त्रान् रक्षो गृहेषु वै। स्वाध्यायनिरतांश्चैव यातुधानान् ददर्श सः रावणस्तव संयुक्तान् गर्जतो राक्षसानपि। राजमार्गं समावृत्य स्थितं रक्षोबलं महत् ददर्श मध्यमे गुल्मे रावणस्य चरान् बहून्। दीक्षितान् जटिलान् मुण्डान् गोजिनाम्बरवाससः दर्भमुष्टिप्रहरणान् अग्निकुण्डायुधांस्तथा कूटमुद्गरपाणींश्च दण्डायुधधरानपि एकाक्षानेककर्णांश्च लम्बोदरपयोधरान् कराळान् भुग्नवक्त्रांश्च विकटान् वामनांस्तथा धन्विनः खड्गिनश्चैव शतघ्नीमुसलायुधान् परिघोत्तमहस्तांश्च विचित्रकवचोज्ज्वलान् नातिस्थूलान् नातिकृशान् नातिदीर्घातिह्रस्वकान् नातिगौरान् नातिकृष्णान् नातिकुब्जान् न वामनान् विरूपान् बहुरूपांश्च सुरूपांश्च सुवर्चसः। भजेन्पताकिनश्चैव ददर्श विविधायुधान् शक्तिवृक्षायुधांश्चैव पट्टिशासनिधारिणः।
क्षेपणी पाशहस्तांश्च ददर्श स महाकपिः। सृग्विणः स्वनुलिप्तांश्च वराभरणभूषितान् नानावेशसमायुक्तान् यथा स्वैरगतान् बहून्। तीक्ष्णशूलधरांश्चैव वज्रिणश्च महाबलान् शतसाहस्रमव्यग्रम् आरक्षम् मध्यमम् कपिः। रक्षोऽधिपतिनिर्दिष्टम् ददर्शान्तः पुराग्रतः स तदा तद्गृहम् दृष्ट्वा महाहाटकतोरणम् राक्षसेन्द्रस्य विख्यातम् अद्रिमूर्ध्निप्रतिष्ठितम्। पुण्डरीकावतम् साभिः परिकाभिरलङ्कृतम् प्राकारावृतमत्यन्तम् ददर्श स महाकपिः। त्रिविष्टपनिभम् दिव्यम् दिव्यनादनिनादितम् वाजिहेषितसङ्घुष्टम् नादितम् भूषणैस्तदा। रथैर्यानैर्विमानैश्च तथा हयगजैः शुभैः वारणैश्च चतुर्दन्तैः श्वेताभ्रनिचयोपमैः। भूषितम् रुचिरद्वारम् मत्तैश्च मृगपक्षिभिः रक्षितम् सुमहावीरैः यातुधानैः सहस्रशः। राक्षसाधिपतेर्गुप्तम् आविवेशगृहम् कपिः। स हेमजाम्बूनदचक्रवाळम् महार्हमुक्तामणिभूषितान्तम् परार्थ्यकालागरुचन्दनाक्तम् स रावणान्तःपुरमाविवेश। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुंदरकांडे चतुर्थः सर्गः समाप्तः।